ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जुहोमि स्वाहा अकार्यकार्यवकीर्णीस्तेनो भ्रूणः गुरुकल्पदः परुलोपामघमर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुरोदयस्व प्रवदन्ति धीरा आह आक्रान् समुद्रः प्रथमे विधर्मम् जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत् सोमो वावृधे सुवान इन्दुः सत्यम् इन्द्रेषिता आद्यपश्यमत्सन्तु मा तत्समृद्धिगतसौ करोति अन्वितेऽहम् कृतकुम्भभिः यो मे घोरमचीपाराद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना आद्यवमर्शतु सोऽहमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः नाकस्य पृष्ठमारुह्य गच्छेत् ब्रह्म सलोकताम् यश्चाप्सु वरुणस्य पुनात्मघमर्षणः इमम् मे गङ्गे यमुने सरस्वति श्रुतुद्रिस्तोमगूसच तापरुष्णिया असिक्निया मरुद्वृधे वितस्तयार्जीकीये शृणव्या कृतम् च सत्यम् चाभिद्धात्तपसोऽध्यजायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधिसंवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् दिवम् च पृथिवीम् चान्तरिक्षमथो सुभः यत्पृथिव्यागोरजस्वमान्तरिक्षे विरोदसि परा आजिता सश्चत्रावश्चत्रावः परा आजिता सो अपापराश्चत्रावः परा आजिता सो अपा परा आजिता सो अपापरा आजिता सः परा आजिता सो अपनिन्यपरा आजिता सः परा आजिता सो अपनि परा आजिता स इति परा आजिता सः अपनिन्यपापनिलायन्ताल्लयन्तान्यपापनिलायन्ताम् निलायन्ताल्लयन्तान्नि निलायन्ताम् लयन्तामिति लयन्ताम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः अञ्जनानन्दनम् वीरम् जानकीशोकनाशनम् कपीशवक्षहन्तारम् वन्दे बोलो कार्यसिद्धिहनुमान् की सद्गुरुनाथ महाराज की।